मातृभाषां स्मृतवान् पण्डितः। कमलकुण्डनामके ग्रामे कोऽपि विद्यालयसोपानं न आरूढवान् आसीत्। अतः काशीं गत्वा शास्त्राध्ययनं ते स्वप्ने अपि चिन्तयितुं न अर्हन्ति स्म। जीवनेन्द्रः नाम पार्श्वग्रामीणः एतत् साधितवान् एव। मातुलं द्रष्टुं सः तदा तदा कमलकुण्डं प्रति आगच्छति स्म। काशीतः आगतं जीवनेन्द्रं द्रष्टुं जनाः नितरां समुत्सुकाः आसन्। तच्च साप्ताहिकवाणिज्यदिनम्। विविधवस्तूनि क्रेतुं विक्रेतुं च जनाः वाणिज्यस्थले सम्मिलिताः आसन्। तत्स्थलं प्रति जीवनेन्द्रः आगच्छति इति वार्ता प्रसृता आसीत्। अतः सर्वे तस्य आगमनं कुतूहलेन प्रतीक्षमाणाः आसन्। अन्ते सूर्यास्तसमये सः आगतः। तं दूरात् एव दृष्ट्वा जनाः रोमाञ्चिताः। सः श्वेतां वेष्टीं काषायवर्णीयं युतकं च धृत्वा उत्तरीयं स्कन्धयोः स्थापितवान् आसीत्। श्मश्रुलः सः पाण्डित्यसूचकम् उष्णीषं धृतवान् आसीत्। कण्ठे रुद्राक्षमाला विराजते स्म। दर्शनेन सः विवाहार्थं सिद्धः वरः इव दृश्यते स्म। जनाः तं भक्त्या नमस्कृतवन्तः। सः सर्वेषां शिरसि दक्षिणहस्तं संस्थाप्य मन्दहासपूर्वकम् आशीर्वादं कृतवान्। तेनैव सः कांश्चन आशीर्वादमन्त्रान् अपि उक्तवान्। मन्त्राणां श्रवणात् जनाः रोमाञ्चिताः जाताः। महापण्डितस्य मेलनम् आशीर्वादप्राप्तिः च सौभाग्यकारकम् इति ते सर्वे चिन्तितवन्तः। ते तेन सह वार्तालापं कर्तुम् इष्टवन्तः, किन्तु सः यत् वदति तत् कोऽपि अवगन्तुं न शक्नोति स्म। यतः तस्य भाषा प्रौढा भवति स्म, अन्यथा आङ्ग्लभाषया वदति स्म सः। अतः कश्चन ग्रामीणः धैर्येण तं स्मारितवान्। भवतः पाण्डित्यपूर्णां संस्कृतभाषां वयं न अवगच्छामः। आङ्ग्लवाक्यानाम् अपि सा एव स्थितिः। अतः एतैः ग्रामीणैः सह ग्राम्यभाषया एव व्यवहरतु इति। एतत् अङ्गीकृत्य जीवनेन्द्रः ग्राम्यभाषया वक्तुं प्रयत्नं कृतवान्। किन्तु द्वित्रनिमेषाभ्यन्तरे एव सः प्रौढशैलीम् आङ्ग्लभाषां च आश्रितवान्। अतः जनाः चिन्तितवन्तः पञ्चवर्षाभ्यन्तरे एषः मातृभाषाम् अपि विस्मृतवान् अस्ति इति। किञ्चित् पञ्चवर्षाभ्यन्तरे एव कथं मातृभाषां विस्मृतम् अर्हति? पाण्डित्यमदः एतं बाधते, अतः अयम् एव व्यवहरति इति केचन परस्परवार्तालापं कृतवन्तः। यत्र युवकः स्थितः आसीत् तत्र अनतिदूरे केचन मेषद्वयदर्शने निरताः आसन्। युद्धनिरतः कश्चन मेषः पण्डितम् अपश्यत्। पण्डितस्य वेषः तस्य कोपम् अवर्धयत्। प्रायः सः युद्धार्थं सन्नद्धः सन् क्रोधेन शिरः अवनमितवान्। नतशिरस्कान् सर्वदा आशीर्वादेन अनुगृह्णाति स्म खलु पण्डितः। अतः एतदवसरे अपि सः मेषः आशीर्वादम् इच्छति इति चिन्तयित्वा हस्तम् उन्नीय आशीर्वादार्थं सिद्धः सन् अतिष्ठत्। केचन दूरस्थाः अपसरतु पण्डितवर्य इति वदन्तः उच्चैः कोलाहलं कृतवन्तः। किन्तु आशीर्वादसक्तमनस्कः पण्डितः एतत् न श्रुतवान् एव। अत्रान्तरे क्रुद्धः सः मेषः हुङ्कुर्वन् वेगेन आगत्य मुखेन घर्तयित्वा पाण्डितम् अधः अपातयत् एव। भूमौ पतितः पण्डितः नितरां कुपितः। सः कोपवशात् निरन्तरतया मातृभाषया तं मेषम् अवाच्यशब्दैः निन्दितवान्।
मया पाण्डित्यानुगुणः व्यवहारः क्रियमाणः नास्ति इति यावत् सः अवगतवान् तावता कालः अतीतः आसीत्। तस्य गतिं सर्वे दृष्टवन्तः आसन् एव। पण्डितवर्य, अस्माकं दुःखम् अस्ति यत् वराकः एषः मेषः भवता सह कथं व्यवहरणीयम् इति न जानाति इति। एतस्मिन् एव अवसरे अस्माकं सन्तोषः अपि अस्ति यत् भवान् वस्तुतः मातृभाषाम् एतावता अपि न विस्मृतवान् इति कश्चन तरुणः अन्यान् हास्यपूर्वकं पश्यन् उक्तवान्। पण्डितः लज्जितः सन् किमपि अवदन् वस्त्रे संलग्नां धूलिम् अपसारयन् ततः निर्गतवान्। कथा समाप्ता।